हरिः ओ स्फुटं स्फटिकसप्रभं स्फुटितहाटकश्रीजटं शशाङ्कदलशेखरं कपिलफुल्लनेत्रत्रयं तरक्षुवरकृत्तिमद्भुजगभूषणं भूतिमत् कदानुषिति कण्ठते वपुरवेक्षते वीक्षणं त्रिलोचन विलोचने लसति ते ललामायिते स्मरो नियमघस्मरो नियमिनामभूत् भस्मसात् स्वभक्तिलतया वशीकृतवती सतीयं सती स्वभक्तवशगो भवानपि वशी प्रसीद प्रभो महेश महितोऽसि तत्पुरुष पूरुषाग्र्यो भवानघोररिपुघोर ते नवम वामदेवाञ्जलिः नमः सपति जातते त्वमिति पञ्चरूपोऽञ्चितः प्रपञ्चय च पञ्चवृण्मम मनस्तमस्ताडय रसाघनरसानलानिलवियद्विवस्वद्विधुप्रयष्टृषु निविष्टमित्यज भजामि मूर्त्यष्टकम् प्रशान्तमुत भीषणं भुवनमोहनं चेत्यहो वपुंषि गुणपुंषितेऽहमहमात्मनोऽहम्भिदे विमुक्तिपरमाध्वनां तव षडध्वनामास्पदं पदं निगमवेदिनो जगति वामदेवादयः कथञ्चिदुपशिक्षिता भगवतैव संविद्रते वयं तु विरलान्तराः कथमुमेष तन्मन्महे कठोरितकुठारया ललितशूलया बाहया रणड्डमरया स्फुरद्धरिणया सखट्वाङ्गया चलाभिरचलाभिरप्यगणिताभिरुन्नृत्यतश्चतुर्दश जगन्ति ते जय जयेत्ययुर्विस्मयम् पुरुत्रिपुररन्धनम् विविधदैत्यविध्वंसनम् पराक्रमपरम्परा अपि परा न ते विस्मयः अमर्षबलहर्षितक्षुभितवृत्तनेत्रोज्ज्वलज्ज्वलज्ज्वलनहेलया शलभितं हि लोकत्रयम् सहस्रनयनो गुहः सहस्ररश्मिर्विधुः बृहस्पतिरुतापतिः ससुरसिद्धविद्याधराः भवत्पदपरायणाः श्रियमिमामगुप्रार्थिनां भवान् सुरतरुदृशं दिशशिवां शिवावल्लभ तव प्रियतमादतिप्रियतमं सदैवान्तरं पयस्युपहितं घृतं स्वयमिव श्रियो वल्लभं विभिद्य लघुबुद्धयः स्वपरपक्षलक्षायितं पठन्ति हि लुठन्ति ते शठहृदशुचा शुण्ठिताः विलासनिलयश्चिता तव शिरस्ततिर्मालिका कपालमपि ते करे त्वमशिवोऽस्यनन्तर्धियाम् तथापि भवतः पदं शिव शिवेत्यदो जल्पताम् अकिञ्चन न किञ्चन व्रजिनमस्त्यभस्मीभवत् त्वमेव किल कामधक् सकलकाममापूरयन्नपि त्रिनयनः सदा वहसि चात्रिनेत्रोद्भवम् विषं विषधरान् दधत्विवसितेन चानन्दवान् विरुद्धचरितोचिता जगदधीशते भिक्षुता नमः शिव शिवा शिवा शिव शिवार्धकृन्ता शिवम् नमो हर हरा हरा हर हरान्तरीं मे दृशम् नमो भव भवा भव प्रभव भूतये सम्पदां नमो मृड नमो नमो नम उमेश तुभ्यं नमः सतां श्रवणपद्धतिं सरतु सन्नतोक्तेत्यसौ शिवस्य करुणाङ्कुरात् प्रतिकृतात् सदासोदिता इति प्रथितमानसो व्यधितनाम नारायणः शिवस्तुतिमिमां शिवां लिकुचसूरिसूनुसुधीः हरिः ॐ।